वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। अहं हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अहमस्मि। अद्य विभाषा दिक्समासे बहुव्रीहौ इति सूत्रमधिकृत्य मया अध्याप्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संग्रहेण वदामि। प्रथमतः विभाषा दिक्समासे बहुव्रीहौ इति सूत्रस्य अर्थः विव्रियते। एवम् अस्य सूत्रस्य उदाहरणम् उत्तरस्याश्च पूर्वस्याश्च दिशोरन्तरालम् उत्तर पूर्वा इति भवति। चतुर्थी एकवचने उत्तर पूर्वस्यै उत्तर पूर्वायै अनेन सूत्रेण विकल्पेन सर्वनामसंज्ञा विधीयते। अनन्तरम् अस्मिन् सूत्रे दिग्ग्रहणस्य किं प्रयोजनम् इति विचारः क्रियते। कृते दिग्ग्रहणे दिगुपदिष्टे विभाषा अन्यत्र प्रतिषेधः इति विषयः सिद्धो भवति। अनन्तरं समास एव यो बहुव्रीहिः तत्र विभाषा यथा स्यात् दक्षिणोत्तरपूर्वाणामिति द्वन्द्वे मा भूत् विभाषा। अतः बहुव्रीहिग्रहणम् अथवा पुरस्तादपवादन्यायेन द्वन्द्वे च इति प्रतिषेधं न बाधिष्यते इति कल्पः। अथवा दिङ्नामान्यन्तराळे इति प्रतिपदोक्त बहुव्रीहिरेव ग्रहीष्यते इत्यपि विषयः अत्र प्रतिपाद्यते। एवम् अनेके विषयाः सन्ति। संग्रहेण मया मुख्याः अंशाः उक्ताः। इदानीम् अस्य पाठस्य उपोद्घातः संग्रहेण मया उच्यते। अस्य सूत्रस्य विभाषा दिक्समासे बहुव्रीहौ इति सूत्रस्य कोऽर्थः इति सन्देहे एवं वक्तव्यम्। अत्र सर्वनामता वा स्यात् इति। दिक्समासे बहुव्रीहौ सर्वनामसंज्ञा विकल्पेन भवति इति लब्धम्। उत्तरस्याश्च पूर्वस्याश्च दिशोः अन्तराळम् इति विग्रहे दिङ्नामान्यन्तराळे इति सूत्रेण तत्र बहुव्रीहि समासे तत्र उत्तरपूर्वा इति भवति। चतुर्थी विभक्ति एकवचने उत्तरपूर्वा ङे इति स्थिते। अनेन विभाषा दिक्समासे बहुव्रीहौ इति सूत्रेण विकल्पेन सर्वनामसंज्ञा प्रवर्तते किल। सर्वनामसंज्ञायां सर्वनाम्नः स्यात् ह्रस्वश्च इति सूत्रेण ङे प्रत्ययस्य स्याडागमे ह्रस्वे वृद्धिरेति इति सूत्रेण वृद्धौ उत्तरपूर्वस्यै इति रूपं भवति। तत्र सर्वनामसंज्ञायाः अभावपक्षे रमायै इतिवत् उत्तरपूर्वायै इति भवति। याडापः इति सूत्रेण याडागमः। एवम् अस्मिन् सूत्रे दिग्ग्रहणे अकृते किं भवति इत्युक्तौ न ज्ञायते क्व विभाषा क्व न बहुव्रीहौ इति प्रतिषेधः इति न ज्ञायते। कृते दिग्ग्रहणे दिगुपदिष्टे विभाषा भवति अन्यत्र न बहुव्रीहौ इति प्रतिषेधः भवति इति ज्ञायते। अस्मिन् सूत्रे समासग्रहणस्य प्रयोजनं किमिति विचार्यते। समास एव यो बहुव्रीहिः न तु बहुव्रीहिवद्भावेन बहुव्रीहिः तत्र विभाषा यथा स्यात् इत्येतदर्थं समासग्रहणम्। आबाधे च इति सूत्रम्। पीडायां द्योत्यायां द्वे स्तः बहुव्रीहिवच्च इति सूत्रस्य अर्थः। गतगतः गतगता इत्युदाहरणम्। इदानीं तेन सूत्रेण दक्षिणाशब्दस्य द्वित्वे
बहुव्रीहिवद्भावे च कृते दक्षिण दक्षिणा इति रूपं भवति। अत्र दक्षिण दक्षिणस्यै इत्यत्र विभाषा मा भूत्। पश्यन्तु, अयं बहुव्रीहिः परन्तु बहुव्रीहिवद्भावेन बहुव्रीहिः न तु मुख्यः बहुव्रीहिः। अतः अत्र विभाषादिक्समासे बहुव्रीहौ इति सूत्रेण विकल्पेन सर्वनामसंज्ञा न प्रवर्तते, किन्तु सर्वादीनि सर्वनामानि इति सूत्रेण नित्यमेव सर्वनामसंज्ञा प्रवर्तते। अतः दक्षिण दक्षिणस्यै इत्येव रूपं भवति। एवं बहुव्रीहिग्रहणं किमर्थमिति विचारः क्रियते। दक्षिणोत्तरपूर्वाणाम् इति द्वन्द्वे मा भूत् विभाषा इति अत्र बहुव्रीहिग्रहणं कृतं। यदि विभाषा दिक्समासे इत्येव उच्येत तर्हि दक्षिणोत्तरपूर्वाणाम् इति द्वन्द्वेपि अनेन सूत्रेण सर्वनामसंज्ञा प्रवर्तेत। एतदुपरि उच्यते नैतदस्ति प्रयोजनम्। कुतः? द्वन्द्वे च इति प्रतिषेधो भविष्यति। अत्र दक्षिणोत्तरपूर्वाणाम् इत्यत्र द्वन्द्वे च इति सूत्रेणेव प्रतिषेधः भविष्यति। अतः अत्र सर्वनामसंज्ञावारणार्थं सूत्रे बहुव्रीहिग्रहणं नावश्यकं, व्यर्थमेव इति। पुनः आशंका वर्तते, अयुभोः येन नाप्राप्तन्यायेन विभाषादिक्समासे इति सूत्रं यथा द्वन्द्वे च इति निषेधशास्त्रमपि बाधेत। अतः सर्वनामसंज्ञा व्यावृत्त्यर्थं बहुव्रीहिग्रहणम् आवश्यकमेव किल इत्युक्तौ नैतदस्ति। नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति। नाप्राप्ते न बहुव्रीहौ इत्येतस्मिन् प्रतिषेधे इयं विभाषा आरभ्यते इति कृत्वा तस्य बाधको भवति। द्वन्द्वे च इत्येतस्मिन् पुनः प्राप्ते च अप्राप्ते च विभाषादिक्समासे इति सूत्रम् आरभ्यते। कुतः इत्युक्तौ विभाषा जसि इति सूत्रेण द्वन्द्वे जसि विकल्पेन सर्वनामसंज्ञा विहिता खलु। अनन्तरम् अथवा पुरस्तादपवादन्यायेन द्वन्द्वे च इति प्रतिषेधं न बाधिष्यते इति अपरं समाधानमपि अत्र वर्तते। अथवा अस्मिन् सूत्रे लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया दिङ्नामान्यन्तराळे इति प्रतिपदोक्तबहुव्रीहिरेव गृहीष्यते। अतः द्वन्द्वसमास एव न गृहीष्यते। अतः तस्य तत्र प्राप्तिरेव नास्ति। अतः बहुव्रीहिग्रहणं व्यर्थमेव। एतदुपरि अयं विचारः क्रियते, न बहुव्रीहौ इत्यत्र अनुवृत्त्यर्थं बहुव्रीहिग्रहणम् आवश्यकम्। एकैकस्मिन् देहि इति उदाहरणम्। अयुभोः अयम् अभिप्रायः यद्यपि न बहुव्रीहौ इति सूत्रे बहुव्रीहौ इति वर्तते, तथापि विभाषादिक्समासे बहुव्रीहौ इति सूत्रे यदि बहुव्रीहिग्रहणं वर्तते चेत् तदपि अनुवर्तते। बहुव्रीहिरेव यः बहुव्रीहिः इत्युक्तत्वात् मुख्यः बहुव्रीहिरेव गृह्यते। एकैकस्मिन् देहि इति अमुख्यः यः बहुव्रीहिवद्भावेन यः बहुव्रीहिः तत्र न प्रवर्तते इति न बहुव्रीहौ इति निषेधः बहुव्रीहिवद्भावेन यत्र बहुव्रीहिः तत्र न प्रवर्तते इति ज्ञापनार्थम् अत्र बहुव्रीहिपद अनुवृत्त्यर्थं विभाषादिक्समासे इति सूत्रे बहुव्रीहिग्रहणम् आवश्यकं किल इति वर्तते। अनन्तरं वस्त्रान्तराश्च वसनान्तराश्च वस्त्रान्तर वसनान्तराः इत्यत्र अवयव बहुव्रीहावपि निषेधो यथा स्यात् इति तत्र विषयः प्रतिपाद्यते मया तस्मिन् संदर्भे। इदानीं द्वन्द्वसमास इति विभाषाजसि इति प्राप्तं कुत्र? वस्त्रान्तर वसनान्तराः इत्यत्र। तद्वारणाय बहुव्रीहिग्रहणम् आवश्यकम् इति विषयः अत्र प्रतिपाद्यते, स च मया विव्रियते।
प्रथमतः विभाषा दिक्समासे बहुव्रीहौ इति सूत्रस्य सामान्यतः अर्थः मया विव्रियते। विभाषा दिक्समासे बहुव्रीहौ इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामानि इत्यनुवर्तते। अत्र सर्वनामता वा स्यात् इति सूत्रस्य अर्थः। अत्र दिक्समास बहुव्रीहिः इत्युक्तौ कः बहुव्रीहिः? दिङ्नामान्यन्तराळे इति बहुव्रीहिविशेषः अयमिति अस्माभिः सम्भावनीयम्। दिङ्नामान्यन्तराळे इति सूत्रस्य अयमर्थः दिशो नामानि अन्तराळे वाच्ये समस्यन्ते स बहुव्रीहिः इति अर्थः। उदाहरणं विभाषा दिक्समासे बहुव्रीहौ इति सर्वनामसंज्ञायाः उदाहरणप्रदर्शनात् प्राक् दिङ्नामान्यन्तराळे इति बहुव्रीहिः कुत्र प्रवर्तते इति मया प्रदर्श्यते। उत्तरस्याश्च पूर्वस्याश्च दिशः अन्तराळम् इति विग्रहे दिङ्नामान्यन्तराळे इति सूत्रेण बहुव्रीहिसमासे किं भवति? उत्तरपूर्वा इति रूपं भवति। इदानीम् उत्तरपूर्वा शब्दात् चतुर्थी एकवचने उत्तरपूर्वा ङे इति स्थिते अयं दिक्समास बहुव्रीहिः दिङ्नामान्यन्तराळे इति बहुव्रीहिविशेषः अयम्। अतः अनेन सूत्रेण विकल्पेन सर्वनामसंज्ञायां सर्वनाम्नस्याढ्रस्वश्च इति सूत्रेण स्याडागमे ह्रस्वे च कृते उत्तरपूर्वस्यै इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे याडापः इति सूत्रेण याडागमे उत्तरपूर्वायै इति रूपं भवति। विभाषा दिक्समासे बहुव्रीहौ इति सूत्रे दिग्ग्रहणं किमर्थम् इति प्रश्नः वर्तते महाभाष्ये। प्रश्नस्य अयम् आशयः। अयि भोः, अनेन सूत्रेण विकल्पेन सर्वनामसंज्ञा विधीयते। न बहुव्रीहौ इति उत्तरसूत्रेण सर्वनामसंज्ञा निषेधः वर्तते। इदानीं विभाषा समासे बहुव्रीहौ इत्युक्तौ बहुव्रीहिसमासे अनेन विकल्पो वा उत्तरसूत्रेण निषेधो वा इति सन्देहः। तत्र एकत्र निषेधविकल्पयोः अनुपपत्तिः वैयर्ध्यञ्च। एवञ्च तथा वैयर्ध्यं नैव वक्तव्यम्। एवञ्च किं वक्तव्यम्? अनेन सूत्रेण विकल्पः अनन्तरसूत्रेण निषेधः इति तत्सामर्थ्यात् विषयभेदः आश्रीयते। कस्मिंश्चित् विषये विभाषा समासे बहुव्रीहौ इति सूत्रं प्रवर्तते, कस्मिंश्चित् विषये न बहुव्रीहौ इति सूत्रं प्रवर्तते। एवं रीत्या व्यवस्था क्रियते। अतः दिग्ग्रहणं किमर्थम् इति प्रश्नस्य अयम् आशयः। एवञ्च दिग्ग्रहणं विषयभेदः आश्रीयते इति कृत्वा दिग्ग्रहणं व्यर्थम् इति पूर्वपक्षः। इदं समाधानं न व्यर्थम्, दिग्ग्रहणम् आवश्यकमेव। कुत इति चेत् अकृते दिग्ग्रहणे न ज्ञायते क्व विभाषा क्व प्रतिषेधः इति। कृते दिग्ग्रहणे कुत्र विभाषा कुत्र प्रतिषेधः इति ज्ञायते। दिगुपदिष्टे बहुव्रीहौ अर्थात् दिक्शब्देन उच्चरिते विहिते बहुव्रीहौ विभाषा प्रवर्तते। अर्थात् दिङ्नामान्यन्तराळे इति सूत्रेण विहिते बहुव्रीहिसमासे विकल्पेन सर्वनामसंज्ञा प्रवर्तते। अन्यत्र बहुव्रीहौ न बहुव्रीहौ इति सूत्रेण प्रतिषेधः प्रवर्तते इति ज्ञायते। अतः दिग्ग्रहणस्य इदमेव प्रयोजनम्। विभाषा दिक्समासे बहुव्रीहौ इति सूत्रे समासग्रहणं किमर्थम् इति इदानीं विचारः क्रियते। तत्र बहुव्रीहौ इत्यत एव बहुव्रीहिसमासे इत्यर्थः लभ्यते। पुनः समासग्रहणं किमर्थम्? विभाषा दिग्बहुव्रीहौ इत्यनेनैव अलम् इत्युक्तौ समाधानमुच्यते। इदं समासग्रहणं व्यर्थं सत् ज्ञापयति। समास एव यो बहुव्रीहिः
अर्थात मुख्यः बहुव्रीहिः तत्रैव इदं सूत्रं प्रवर्तते न तु बहुव्रीहिवद्भावेन यो बहुव्रीहिः तत्र न प्रवर्तते इति। तत्र विवरणं मया दीयते। आबाधे च इति सूत्रम्। पीडायां द्योत्यायां द्वे स्तः बहुव्रीहिवच्च इति तस्य सूत्रस्य अर्थः। गतगतः गतगता इति। तत्र गतशब्दस्य द्वित्वे एवं बहुव्रीहिवद्भावे समासत्वात् सुब्लुकि विशिष्टात् सुपि गतगतः एवं गताशब्दस्य पीडायां द्योत्यायां द्वित्वे बहुव्रीहिवद्भावे गता गता इति जाते। तत्र बहुव्रीहि समासत्वात् स्त्रियाः पुंवतु इति सूत्रेण पुंवद्भावे विशिष्टात् सुपि गतगता इति रूपं भवति। प्रकृते तेनैव सूत्रेण अर्थात आबाधे च इति सूत्रेण दक्षिणाशब्दस्य द्वित्वम् एवं बहुव्रीहिवद्भावः किं भवति? दक्षिण दक्षिणा इति भवति। दक्षिणा दक्षिणा इति भवति। पूर्वदक्षिणाशब्दस्य पुंवद्भावः दक्षिण दक्षिणा इति भवति। इदानीं दक्षिण दक्षिणाशब्दात् ङे प्रत्यये दक्षिण दक्षिणा ङे इति स्थिते यद्यपि अयमपि दिक्समासः तथापि मुख्यः बहुव्रीहिः नास्ति इति कृत्वा विभाषा दिक्समासे बहुव्रीहौ इति सूत्रं न प्रवर्तते। अर्थात विभाषा दिक्समासे बहुव्रीहौ इति सूत्रेण विकल्पेन सर्वनाम संज्ञा न प्रवर्तते, किन्तु सर्वादीनि सर्वनामानि इति सूत्रेण नित्यमेव सर्वनाम संज्ञा प्रवर्तते। दक्षिण दक्षिणस्यै इत्येव भवति, दक्षिण दक्षिणायै इति न भवति। विभाषा दिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहि ग्रहणस्य प्रयोजनम् इदानीं विचार्यते। विभाषा दिक्समासे इत्येव सूत्रमस्तु इत्युक्तौ अत्रेदं समाधानभाष्यं द्वन्द्वे मा भूत् इति। दक्षिणोत्तर पूर्वाणाम् इति प्रयोगः द्वन्द्वसमासः। दक्षिणा च उत्तरा च पूर्वा च दक्षिणोत्तर पूर्वाः इति भवति। तत्र सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति वार्तिकेन पुंवद्भावात् दक्षिणा शब्दे पुंवद्भावः, उत्तरा शब्दे पुंवद्भावः, अतः दक्षिणोत्तर इति ह्रस्वः श्रूयते। दक्षिणोत्तर पूर्वा शब्दात् षष्ठी बहुवचने दक्षिणोत्तर पूर्वा आम् इत्यत्र अयं द्वन्द्वसमासः अयमपि दिक्समासः। अतः बहुव्रीहौ इत्यनुपादाने विभाषा दिक्समासे इति सूत्रेण विकल्पेन सर्वनाम संज्ञा प्रवर्तेत। अतः कस्मिंश्चित् पक्षे दक्षिणोत्तर पूर्वासाम् इत्यनिष्टरूपापत्तिः। दक्षिणोत्तर पूर्वाणाम् इति एकमेव रूपम् इष्टं, परन्तु विकल्पेन सर्वनाम संज्ञा सद्भावे आमि सर्वनाम्नः सुटु इति सूत्रेण सुडागमे दक्षिणोत्तर पूर्वासामिति अनिष्टरूपापत्तिः। अतः सूत्रे बहुव्रीहि ग्रहणं कृतं। विभाषा दिक्समासे बहुव्रीहौ इति। अयं द्वन्द्वसमासः, बहुव्रीहि समासः नास्ति। अतः अत्र वैकल्पिक सर्वनाम संज्ञा न प्रवर्तते, दक्षिणोत्तर पूर्वासामिति रूपं न भवति। परन्तु महाभाष्ये नैतदस्ति प्रयोजनम् इत्युक्तम्। बहुव्रीहि ग्रहणं व्यर्थमेव। दक्षिणोत्तर पूर्वाणाम् इत्यत्र सर्वनाम संज्ञा व्यावृत्त्यर्थं बहुव्रीहि ग्रहणं नावश्यकं। द्वन्द्वे च इति सूत्रेणैव
तत्र सर्वनामसंज्ञा निषेधः सिद्ध्यति। अतः तत्र सर्वनामसंज्ञा निवृत्त्यर्थं सूत्रे बहुव्रीहिग्रहणं नावश्यकम् इति महाभाष्ये प्रतिपादितम्। एतावत्पर्यन्तं विभाषा दिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणं व्यर्थम् इत्युपपादितम्। दक्षिणोत्तरपूर्वाणाम् इत्यत्र द्वन्द्वे च इति सूत्रेणैव सर्वनामसंज्ञा निषेधः प्रवर्तते। अतः तत्र सर्वनामसंज्ञा वारणार्थं सूत्रे बहुव्रीहिग्रहणं नावश्यकम् इति प्रतिपादितं किल। इदानीम् अयं विचारः प्रवर्तते। येन न प्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति परिभाषा वर्तते। तया परिभाषया इदं विभाषादिक्समासे इति शास्त्रं यथा न बहुव्रीहौ इति शास्त्रं बाधते एवं द्वन्द्वे च इति शास्त्रमपि बाधेत इति पूर्वपक्षः। किञ्चित् विवरणं मया दीयते। येन न प्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इत्यत्र न प्राप्ते इति नैद्वयं वर्तते। नैद्वयं दार्ढ्यबोधनाय प्रयुज्यते। यत्कर्तृक आवश्यक प्राप्तौ यः विधिः आरभ्यते सः विधिः तस्य बाधको भवति इति परिभाषायाः अर्थः। उदाहरणं पश्यन्तु। आद्गुणः इति सूत्रम्। अवर्णादचिपरे गुणः एकादेशः स्यात् इति सूत्रार्थः। रमेशः, देवेन्द्रः, गङ्गोदकम् इत्यादीनि उदाहरणानि। इदं भवद्भिः ज्ञातव्यम्। अस्मिन् सूत्रे किमुक्तम्? अवर्णादचिपरे पूर्वपरयोः गुणः एकादेशः स्यात् इत्युक्तम्। इदं तु भवद्भिः स्मर्तव्यम्। अनन्तरं वृद्धिरेचि इति सूत्रेण अवर्णादेचिपरे वृद्धिरेकादेशः स्यात् इत्युच्यते। कृष्णैकत्वं, देवैश्वर्यं, गङ्गौघः इत्यादीनि उदाहरणानि तत्र उच्यन्ते। तत्र किमुक्तम्? अवर्णात् एचि परे इत्युक्तम्। एच् अपि अच् प्रत्याहारान्तर्गत एव। एच् प्रत्याहारे ये वर्णाः उच्यन्ते ते अच् प्रत्याहारान्तर्गतवर्णा एव। अतः एचि परे आद्गुणः इति सूत्रेण गुण एव प्राप्तः। यत्कर्तृक अवश्यप्राप्तौ आद्गुणः इति सूत्रेण अवश्यप्राप्तौ वृद्धिरेचि इति शास्त्रम् आरभ्यते इति कृत्वा इदं वृद्धिरेचि इति शास्त्रम् आद्गुणः इति शास्त्रस्य अपवादभूतं भवति, बाधकं भवति। अतः एचि परे आद्गुणः इति न प्रवर्तते किन्तु वृद्धिरेचि इत्येव प्रवर्तते। वृद्धिरेचि इति शास्त्रम् अपवादशास्त्रम्, आद्गुणः इति शास्त्रं सामान्यशास्त्रं, वृद्धिरेचि इति शास्त्रं विशेषशास्त्रम्। इदानीं न बहुव्रीहौ इति नाप्राप्ते अवश्यप्राप्ते विभाषा दिक्समासे बहुव्रीहौ इति शास्त्रम् आरभ्यते। एवञ्च इदं विभाषा दिक्समासे इति वैकल्पिक सर्वनामसंज्ञा विधायकं शास्त्रं यथा न बहुव्रीहौ इति शास्त्रं बाधते एवं द्वन्द्वे च इति नाप्राप्ते इदं शास्त्रमारभ्यते इति कृत्वा इदं विभाषादिक्समासे बहुव्रीहौ इति शास्त्रं द्वन्द्वे च इति शास्त्रमपि बाधेत। एवञ्च दक्षिणोत्तरपूर्वाणाम् इत्यत्र वैकल्पिक सर्वनामसंज्ञा प्रवृत्तिः अस्ति।
तद्वारणार्थं सूत्रे बहुव्रीहि ग्रहणम् आवश्यकमेव किल इति पूर्वपक्षः। समाधानमिदम् अयि भोः येन नाप्राप्तन्यायस्य अयं विषयः नास्ति। कुतः इत्युक्तौ द्वन्द्वे च इति निषेधस्य निषेधः कश्चन विधिः अस्ति विभाषा जसि इति। जसि द्वन्द्वे विकल्पेन सर्वनामसंज्ञा विधीयते। एवञ्च द्वन्द्वे च इति निषेधे प्राप्ते अप्राप्ते च विभाषादिक्समासे इति सूत्रम् आरभ्यते इति कृत्वा अवश्यप्राप्तिः नास्ति इति कृत्वा इदं विभाषादिक्समासे इति शास्त्रं द्वन्द्वे च इति शास्त्रस्य बाधकं न भवति, अपवादभूतं न भवति। अतः दक्षिणोत्तरपूर्वाणाम् इत्यत्र द्वन्द्वसमासे द्वन्द्वे च इति निषेध एव प्रवर्तते इति कृत्वा तत्र सर्वनामसंज्ञा व्यावृत्त्यर्थं सूत्रे बहुव्रीहिग्रहणं व्यर्थमेव। पुनः बहुव्रीहौ इति पदस्य वैयर्थ्यम् इदानीम् अन्यथा प्रकारेण प्रतिपाद्यते। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषा। स्व अव्यवहितान् विधीन् एव पुरस्तादपवादाः बाधन्ते न तु व्यवहितान् विधीन् इति। तत्र उदाहरणं मया प्रदर्श्यते। अतो गुणे इति पररूपविधायकं शास्त्रम् अपवादशास्त्रं कस्य बाधकं भवति? स्व अव्यवहितस्य अकस्सवर्णे दीर्घः इत्यस्यैव तच्छास्त्रम् अपवादः, न तु प्रथमयोः पूर्वसवर्णः इत्यस्यापि। अतः किं भवति? रामाः इत्यत्र राम जस् इति स्थिते यद्यपि अतो गुणे इति प्राप्तं, प्रथमयोः पूर्वसवर्णः इत्यपि प्राप्तं, परन्तु तत्र परत्वात् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घ एव प्रवर्तते। कुतः? अतो गुणे इति शास्त्रस्य अबाधकत्वात्, पूर्वसवर्णदीर्घस्य अबाधकत्वात्। एवमेव विभाषादिक्समासे बहुव्रीहौ इति सूत्रस्य अव्यवधाने न बहुव्रीहौ इति शास्त्रं वर्तते। व्यवहितं द्वन्द्वे च इति शास्त्रम्। एवञ्च विभाषादिक्समासे बहुव्रीहौ इति पुरस्तादपवादः अनन्तरविधिं न बहुव्रीहौ इति शास्त्रमेव बाधते, न तु द्वन्द्वे च इति प्रतिषेधं बाधिष्यते। एवञ्च दक्षिणोत्तरपूर्वाणाम् इत्यत्र द्वन्द्वे च इति निषेधसिद्ध्या तत्र सर्वनामसंज्ञा व्यावृत्त्यर्थं बहुव्रीहिग्रहणं नावश्यकं, व्यर्थमेव। बहुव्रीहौ इति पदस्य वैयर्थ्य प्रदर्शनार्थम् अन्यः उपायः महाभाष्ये प्रदर्श्यते। लक्षण प्रतिपदोक्त परिभाषया वारणं भवति इति तत्र विव्रियते मया। अयि भोः, या पूर्वा सा उत्तरा यस्य उन्मुग्धस्य सः पूर्वोत्तरः। पूर्वोत्तर शब्दः इदानीम् अकारान्तः। इदानीं चतुर्थी विभक्ति एकवचने तस्मै पूर्वोत्तराय देहि इति प्रयोगः कर्तव्यः। पूर्वोत्तर शब्दात् ङे प्रत्यये पूर्वोत्तरा ङे इति स्थिते इदानीं मया इदं पृथ्यते, प्रश्नः क्रियते। अत्र पूर्वोत्तरा ङे इत्यत्र विभाषादिक्समासे बहुव्रीहौ इति सर्वनामसंज्ञा विकल्पः कुतो न प्रवर्तते? अयञ्च दिक्समास बहुव्रीहिः।
इत्युक्तौ भवद्भिः किं समाधानं दीयते? लक्षणप्रतिपदोक्तपरिभाषया तत्र सर्वनामसंज्ञाविकल्पः न भवति इति भवद्भिः उच्यते। प्रतिपदोक्तः दिङ्नामान्यन्तराळे इति बहुव्रीहिरेव गृह्यते। अयन्तु अनेकमन्यपदार्थे इति सूत्रेण विहितः बहुव्रीहिः। अतः अत्र विभाषादिक्समासे बहुव्रीहौ इति सूत्रं न प्रवर्तते इति किल भवद्भिरुच्यते। एवमेव दक्षिणोत्तरपूर्वाणामित्यत्रापि अयं प्रतिपदोक्त दिङ्नामान्यन्तराळे इति सूत्रविहितः समासः नास्ति। अयि भोः, अयं द्वन्द्वसमासः। दिङ्नामान्यन्तराळे इति सूत्रविहितः बहुव्रीहिसमासः अयं नास्ति। अतः अत्र विभाषादिक्समासे इत्युक्तावपि सर्वनामसंज्ञा वारिता। अतः अत्र सर्वनामसंज्ञावारणार्थं बहुव्रीहिग्रहणं नैव कर्तव्यं, व्यर्थमेव। इदानीं विभाषादिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणस्य प्रयोजनं किञ्चित् विचार्यते। एतावत्पर्यन्तं बहुव्रीहिग्रहणं व्यर्थमिति प्रतिपादितम्। इदानीं किञ्चित् आशङ्क्यते, न बहुव्रीहौ इति उत्तरसूत्रे अनुवृत्त्यर्थं विभाषादिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणं क्रियते इति। अयि भोः, न बहुव्रीहौ इति सूत्रे एव बहुव्रीहिग्रहणमस्ति। पुनः तत्र बहुव्रीहिपदं कुतः अनुवर्तनीयम् इत्युक्तौ अनुवर्तने प्रयोजनम् अस्ति। द्वितीयं बहुव्रीहिग्रहणं कर्तव्यमेव। न बहुव्रीहौ पुनः बहुव्रीहौ इति अनुवर्तते। अयमर्थः लभ्यते। बहुव्रीहिरेव यो बहुव्रीहिः मुख्यः बहुव्रीहिः तत्र सर्वनामसंज्ञानिषेधः यथा स्यात् इति न बहुव्रीहौ इति सूत्रस्य अर्थः सम्पन्नः। कदा? बहुव्रीहिग्रहणे अनुवर्तमाने सति। एवञ्च अत्र बहुव्रीहिग्रहणस्य अनुवृत्त्यर्थं विभाषादिक्समासे इति सूत्रे बहुव्रीहिग्रहणं कर्तव्यम्। उदाहरणं किम् इत्युक्तौ बहुव्रीहिवद्भावेन यः बहुव्रीहिः एकैकस्मै इति प्रयोगः। एकं बहुव्रीहिवतु इति सूत्रेण एकशब्दस्य द्विरुक्तिः बहुव्रीहिवद्भावश्च भवति। एकैकः इति प्रयोगः चतुर्थी एकवचने। अत्र एकैकाङ्येति स्थिते यद्यपि अयं बहुव्रीहिः तथापि न बहुव्रीहौ इति निषेधः अत्र न प्रवर्तते। कुतो न प्रवर्तते इत्युक्तौ अयम् अमुख्यः बहुव्रीहिः, बहुव्रीहिवद्भावेन बहुव्रीहिः। अतः अत्र न बहुव्रीहौ इति निषेधः न प्रवर्तते। किन्तु सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञायाम् एकैकस्मै इति रूपं भवति। एवञ्च न बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणस्य अनुवृत्त्यर्थं विभाषादिक्समासे इति सूत्रे बहुव्रीहिग्रहणं कर्तव्यम् इति पूर्वपक्षः आगतः। अत्रेदं समाधानमुच्यते। न बहुव्रीहौ इति सूत्रे अनुवृत्त्यर्थं बहुव्रीहिग्रहणं कर्तव्यमिति किल भवद्भिरुक्तम्। एतन्नास्ति प्रयोजनम्। अयि भोः, विभाषादिक्समासे इत्येव अस्तु। न बहुव्रीहौ इति सूत्रे समासे इत्यनुवर्तते। तेन बहुव्रीहिं विशेषयिष्यामः। समासो यो बहुव्रीहिः अर्थात् मुख्यः तत्रैव सर्वनामसंज्ञानिषेधः। एकैकस्मै इत्यत्र अमुख्यः बहुव्रीहिः इति कृत्वा न बहुव्रीहौ इति निषेधः न प्रवर्तते, किन्तु सर्वनामसंज्ञा प्रवर्तते। एवञ्च
न बहुव्रीहौ इत्यत्र अनुवृत्त्यर्थं बहुव्रीहिग्रहणं न कर्तव्यं समासग्रहणमेव अनुवर्तताम् इति बहुव्रीहिग्रहणस्य वैयर्थ्यं स्थापितम्। विभाषा दिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणं व्यर्थम् इति एतावत्पर्यन्तम् उक्तम्। महाभाष्ये विभाषादिक्समासे बहुव्रीहौ इति सूत्रस्य अन्ते बहुव्रीहिग्रहणस्य सार्थक्यं किञ्चित् प्रदर्शितं, तत् मया उच्यते। न बहुव्रीहौ इति उत्तरसूत्रे अनुवृत्त्यर्थम् अत्र बहुव्रीहिग्रहणं कर्तव्यम् इति। यदि बहुव्रीहिग्रहणं नानुवर्तते तर्हि किं भवति इत्युक्तौ मुख्यस्य बहुव्रीहेरेव प्रतिषेधः भवेत् अथवा स्वतन्त्रस्य बहुव्रीहेरेव प्रतिषेधः भवेत्, अवयवभूतस्य बहुव्रीहेः प्रतिषेधः न स्यात्। यत्र स्वतन्त्रः बहुव्रीहिः नास्ति, अवयवभूतः बहुव्रीहिः अस्ति, तत्रापि न बहुव्रीहौ इति सर्वनामसंज्ञा प्रतिषेधसिद्ध्यर्थम् अस्मिन् सूत्रे बहुव्रीहिग्रहणम् अवश्यम् अनुवर्तनीयम्। अनुवृत्त्यर्थं नाम न बहुव्रीहौ इति सूत्रे अनुवृत्त्यर्थं पूर्वसूत्रे विभाषादिक्समासे बहुव्रीहौ इति सूत्रे बहुव्रीहिग्रहणं कर्तव्यम्। किमुदाहरणम् इत्युक्तौ उच्यते। तत्र वस्त्रम् अन्तरम् येषान्ते इति लौकिकविग्रहे बहुव्रीहि समासे वस्त्रान्तराः इति रूपं भवति। एवं वसनम् अन्तरम् येषान्ते वसनान्तराः इति रूपं भवति। इदं भवद्भिः ध्यातव्यम्। अयं स्वतन्त्र बहुव्रीहि समासः उभयत्रापि। उभयत्र बहुव्रीहि समासः अयम्, अतः न बहुव्रीहौ इति सूत्रेण सर्वनामसंज्ञा निषेधः प्रवृत्तः, अन्तरशब्दस्य सर्वनामसंज्ञा नास्ति, अतः जससि इति सूत्रेण शी आदेशः न प्रवृत्तः। अत एव वस्त्रान्तराः वसनान्तराः इति प्रयुक्तं मया। तद् भवद्भिः अवश्यं ध्यातव्यम्। अत्र सर्वनामसंज्ञा निषेधः प्रवृत्तः इति भवद्भिः ज्ञातव्यम्। एवञ्च वस्त्रान्तराः इति एकः बहुव्रीहिः, वसनान्तराः इति अन्यः बहुव्रीहिः। इदानीम् अनयोः द्वन्द्वसमासः क्रियते। वस्त्रान्तराश्च वसनान्तराश्च। वस्त्रान्तर जस् वसनान्तर जस् इति अलौकिकविग्रहे, चार्धे द्वन्द्वः इति सूत्रेण इतरेतरयोग द्वन्द्वे वस्त्रान्तर वसनान्तर इति जाते वस्त्रान्तर वसनान्तर इति द्वन्द्वसमासस्य कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां तस्मात् द्वन्द्वशब्दात् जसि वस्त्रान्तर वसनान्तर जस् इति स्थिते अत्र किं भवति? वस्त्रान्तर वसनान्तराः इति रूपं किल तत्र वक्तव्यम्। तत्र अयं द्वन्द्वसमासः। विभाषा जसि इति सूत्रेण जसि विकल्पेन सर्वनामसंज्ञा विहिता।
इयं वैकल्पिक सर्वनाम संज्ञा अत्र कुतो न भवति? वैकल्पिक सर्वनाम संज्ञायां जशस्सी इति सूत्रेण शी आदेशः कुतो न भवति? इत्युक्तौ इदं समाधानं वक्तव्यं न बहुव्रीहौ इति सूत्रेण अत्र सर्वनाम संज्ञा निषेधः प्रवृत्तः, अतः विभाषा जसि इति वैकल्पिक सर्वनाम संज्ञा न प्रवृत्ता इति भवद्भिः वक्तव्यम्। परन्तु अयं बहुव्रीहिः द्वन्द्व घटकः बहुव्रीहिः अवयवभूतः। स्वतन्त्रस्य बहुव्रीहेः सर्वनाम संज्ञा प्रतिषेध प्रवृत्तौ तत्सूत्रं चरितार्थम्। इदमेव उदाहरणं वस्त्रान्तराः वसनान्तराः इति। अत्र अवयवभूत बहुव्रीहौ सर्वनाम संज्ञा निषेधः कथं प्रवर्ततां न बहुव्रीहौ इति सूत्रेण? इत्युक्तौ अत्र न बहुव्रीहौ इति सूत्रे बहुव्रीहौ इति पदम् अनुवृत्तं विभाषादिक् समासे बहुव्रीहौ इति सूत्रात् अनुवृत्ति सामर्थ्यात् अयमर्थः ज्ञाप्यते। यः द्वन्द्व घटकः अवयवभूतः बहुव्रीहि तस्यापि सर्वनाम संज्ञा निषेधः यथा स्यात् इति। एवञ्च वस्त्रान्तर वसनान्तर जस् इत्यत्र अवयवभूत बहुव्रीहेरपि सर्वनाम संज्ञा निषेध प्रवृत्तेः विभाषा जसि इति सूत्रेण वैकल्पिक सर्वनाम संज्ञा न प्रवृत्ता, जशस्सी इति सूत्रेण शी आदेशः नास्ति, वस्त्रान्तर वसनान्तरे इति अनिष्टं रूपं न भवति, किन्तु वस्त्रान्तर वसनान्तराः इति रूपमेव भवति। एवञ्च महाभाष्ये अस्य सूत्रस्य अन्ते न बहुव्रीहौ इति उत्तरसूत्रे अनुवृत्त्यर्थम् अस्मिन् सूत्रे अर्थात् विभाषादिक् समासे बहुव्रीहौ इति सूत्रे बहुव्रीहि ग्रहणं कर्तव्यम् इति प्रतिपादितम्।